चतुर्नवतितमः सर्गः। तानि नागसहस्राणि सारोहाणि च वाजिनां रतानां त्वग्निवर्णानां सद्वजानां सहस्रशः राक्षसानां सहस्राणि गदापरे गयोधिनां काञ्चनध्वजचित्राणां शौराणां कामरूपिणां निहतानि शरैर्दीप्तैस्तप्तकाञ्चनभूषणैः रावणेन प्रयुक्तानि रामेणाक्लिष्टकर्मणा दृष्ट्वा श्रुत्वा च सम्भ्रान्ता हतशेषा निशाचराः राक्षस्यश्च समागम्य दीनाश्चिन्तापरिप्लुताः विधवा हतपुत्राश्च क्रोशन्त्यो हतबान्धवाः राक्षस्य सह सङ्गम्य दुःखार्था पर्यदेवयन् कथं शूर्पनखा वृद्धा करालार्निर्णतोदरी आससाद वने रामं कन्दर्पसमरूपिणम् सुकुमारं महासत्त्वं सर्वभूत हिते रथं तं दृष्ट्वा लोकवध्यासा हीनरूपा प्रकामिता कथं सर्वगुणैर्हीना गुणवन्तं महोजसं सुमुखं दुर्मुखी रामं कामयामास राक्षसी जनस्यास्याल्पभाग्यत्वात् वलिनी श्वेतमूर्धजा अकार्यमपहास्यं च सर्वलोकविगर्हितं राक्षसानां विनाशाय दूषणस्य करस्य च चकारा प्रतिरूपासा राघवस्य प्रदर्शनं तन्निमित्तमिदं वैरं रावणेन कृतं महत् वधाय सीता सानीता दशग्रीवेण रक्षसा न च सीतां दशग्रीवः प्राप्नोति जनकात्मजां बद्धं बलवता वैरम् अक्षयं राघवेण च वैदेहीं प्रार्थयाणं तं विराधं प्रेक्ष्य राक्षसं हतमेकेन रामेण पर्याप्त तन्निदर्शनं चतुर्दशसहस्राणि रक्षसां भीमकर्मणां निहतानि जनस्थाने शरैरग्निशिखोपमैः करश्च निहतसङ्ख्ये दूषणस्त्रिशिरास्तथा शरैरादित्यसङ्काशैः पर्याप्तं तन्निदर्शनं हतो योजनबाहुश्च कबन्धो रुधिराशनः क्रोधान्नादं नदन् सोऽथ पर्याप्तं तन्निदर्शनं जघानबलिनं रामः सहस्रनयनात्मजम् वालिनं मेरुसङ्काशं पर्याप्तं तन्निदर्शनं ऋष्यमुखे वसंश्चैव दीनो भग्नमनोरथः सुग्रीवप्रापितो राज्यं पर्याप्तं तन्निदर्शनं
धर्मार्थसहितं वाक्यं सर्वेषां रक्षसां हितं युक्तं विभीषणेनोक्तं मोहात् तस्य न रोचते विभीषणवचकुर्यात् यदि स्म धनधावनुजः श्मशानभूता दुःखार्था नेयं लङ्का भविष्यति कुम्भकर्णं हतं श्रुत्वा राघवेण महाबलम् अतिकायं च दुर्मर्शं लक्ष्मणेन हतं तदा प्रियं चेन्द्रजितं पुत्रं रावणो नावबुध्यते मम पुत्रो मम भ्राता मम भर्तारणे हतः इत्येष श्रूयते शब्दो राक्षसीनां कुले कुले शाश्व रथाश्वनागाश्च हतास्तत्र तत्र सहस्रशः रथाश्वनागाश्च हतास्तत्र तत्र सहस्रशः रणे रामेण शूरेण हताश्चापि पदातयः रुद्रो वा यदि वा विष्णोर्महेन्द्रो वा शतक्रतुः हन्ति नो रामरूपेण यदि वा स्वयमन्तकः हतप्रवीरारामेण निराशा जीविते वयम् अपश्यन्त्यो भयस्यान्तम् अनाथा विलपामहे रामहस्तादशग्रीवः शूरो दत्तमहावरः इदं भयं महाघोरं समुत्पन्नं न बुध्यते तं न देवा न गन्धर्वा न पिशाचा न राक्षसाः उपसृष्टं परित्रातुं शक्ता रामेण संयुगे उत्पातश्चापि दृश्यन्ते रावणस्य रणे रणे कथयन्ति हि रामेण रावणस्य निबर्हणम् पितामहेन प्रीतेन देवदानवराक्षसैः रावणस्याभयं दत्तं मनुष्येभ्यो न याचितं तदिदं मानुषं मन्ये प्राप्तं निःसंशयं भयं जीवितान्तकरं घोरं रक्षसां रावणस्य च पीड्यमानास्तु बलिना वरदानेन रक्षसा दीप्तैस्तपोभिर्विबुधाः पितामहमपूजयन् देवतानां हितार्थाय महात्मा वै पितामहः उवाच देवतास्तुष्ट इदं सर्वामहद्वचः अद्य प्रभृते लोकां स्त्रीन् सर्वे दानवराक्षसाः भयेन प्रभृता नित्यं विचरिष्यन्ति शाश्वतम् दैवतैस्तु समागम्य सर्वैश्चेन्द्र पुरोगमैः वृषध्वजस्त्रिपुरः महादेवप्रतोषितः प्रसन्नस्तु महादेवो देवानेतत्वचो ब्रवीत् उत्पत्स्यते हितार्थं वो नारी रक्षक्षया वः एषा देवैः प्रयुक्ता तु क्षुत्
यथा दानवान् पुरा भक्षयिष्यते नः सर्वान् राक्षसाग्निसरावणान्। रावणस्यापणीतेन दुर्विनीतस्य दुर्मतेः अयं निष्ठानको घोरः शोकेन समभिप्लुतः। तं न पश्यामहे लोके यो न शरणदो भवेत्। राघवेनोपसृष्टानां कालेनेव युगक्षये। नास्ति न शरणं किञ्चिद्भये महति तिष्ठतां। दावाग्निवेष्टितानां हि करेणूनां यथावने। प्राप्तकालं कृतं तेन पौलस्त्येन महात्मना। यत एव भयं दृष्टं तमेव शरणं गतः। इतेव सर्वा रजनीचरस्त्रियः परस्परं सम्परेरभ्य बाहुभिः। विषेदुरार्ता ते भयाभिपीडिता विनेदुरुच्चैश्च तदा सुदारुणम्। इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे चतुर्नवतितमः सर्गः।